गोविन्द नाम संकीर्तनम् गोविन्द गोविन्द नारायणाखिल गुरो भगवन्नमस्ते 98வது दशकम् निष्कल ब्रह्मम् முதல் श्लोकम् यस्मिन्नेतद्विभातम् यतनिदमभवत् येन चेदम् ययेतत् यस्मादुत्तीर्णरूपः खलु सकलमिदम् भासितम् यस्य भासा यो वाचाम् दूरदूरे पुनरपि मनसाम् यस्य देवा मुनीन्द्राः नो विद्युस्तत्त्वरूपम् किमु पुनरपरे कृष्ण तस्मै नमस्ते। இரண்டாவது श्लोकम् जन्माथो कर्म नाम स्फुटमिह गुणदोषादिकम् वानयस्मिन् लोकानामूतये यः स्वयमनुभजते तानि मायानुसारी बिभ्रच्छत्तीररूपोऽपि च बहुतर रूपो वबाद्यद्भुतात्मा तस्मै कैवल्यधाम्ने पररस परिपूर्णाय विष्णो नमस्ते। மூன்றாவது श्लोकम् नोतीर्यञ्चम् न मर्त्यम् न च सुरमसुरम् न स्त्रियम् नो पुमांसम् न द्रव्यम् कर्म जातिम् गुणमपि सदसद्वापि ते रूपमाहुः शिष्टम् यस्यानिषेधे सति निगमशतैः लक्षणावृत्तितस्तत् कृच्छ्रेणा वेद्यमानम् परमसुखमयम् भाति तस्मै नमस्ते। నాలుగవది श्लोकम् मायायां बिम्बितस्त्वम् सृजसि महदहङ्कार तन्मात्रभेदैः भूतग्रामेन्द्रियाद्यैः अपि सकल जगत् स्वप्न संकल्पकल्पम् भूयः संहृत्य सर्वम् कमट इव पदान् आत्मना कालशक्त्या गम्भीरे जायमाने तमसि वितिमिरो भासि तस्मै नमस्ते। ఐదవది श्लोकम् शब्द ब्रह्मेति कर्मेति अनुरिति भगवन् काल इत्यालपन्ति त्वामेकं विश्वहेतुम् सकलमयतया सर्वथा कल्प्यमानम् वेदान्तैर्यत्तु गीतम् पुरुष परचिदात्माभिधम् तत्तु तत्त्वम् प्रेक्षामात्रेण मूल प्रकृति विकृतिकृत् कृष्ण तस्मै नमस्ते। ఆరవది श्लोकम् सत्त्वेनासक्तया वा न च खलु सदसत्त्वेन निर्वाच्य रूपा धत्तेया सावविद्या गुणफणिमतिवत् विश्वदृश्यावभासम् विद्यात्वं सैव याता श्रुतिवचनलवैः यत्कृपास्यन्दलाभे संसारारण्य सद्य सृटन परशुताम् एति तस्मै नमस्ते। ఏడవది श्लोकम् भूषासु स्वर्णवद्वा जगति घटशरावादिके मृत्तिकावत् तत्त्वे सञ्चिन्त्यमाने स्फुरति तदधुनापि द्वितीयं वपुस्ते स्वप्नद्रष्टुप्रबोधे तिमिरलय विधौ
जीर्णरज्जोश्च यद्वत् विद्यालाभे तथैव स्फुटमपि विकसेत् कृष्ण तस्मै नमस्ते। एटावद् श्लोकम् यद्भीत्योदेति सूर्यो दहति च दहनो वाति वायुस्तथान्ये यद्भीता पद्मजाद्याः पुनरुचितबलीनाहरन्तेऽनुकालम् येनैवारोपिताः प्राङ् निजपदमपि ते चावितारश्च पश्चात् तस्मै विश्वं नियन्त्रे वयमपि भवते कृष्ण कूर्म प्रणामम्। 9వ श्लोकम् त्रैलोक्यं भावयन्तं त्रिगुणमयमिदं त्रयक्षरस्यैकवाच्यं त्रीशानामैक्यरूपं त्रिभिरपि निगमैः गीयमानस्वरूपम् तिस्रोऽवस्थाविदन्तं त्रियुग निजुषं त्रिक्रमाक्रान्तविश्वं त्रैकाल्ये भेदहीनं त्रिविरहमनिशं योगभेदैर्भजे त्वाम्। 10వ श्लोकम् सत्यं शुद्धं विबुद्धं जयति तव वपुर्नित्यमुक्तं निरीहं निर्द्वन्द्वं निर्विकारं निखिल गुणगणा व्यञ्जनाधारभूतं निर्मूलं निर्मलं तन् निरवधि महिमोल्लासि निर्लीनमन्तः निस्सङ्गानां मुनीनां निरुपम परमानन्द सान्द्र प्रकाशम्। कडेसी श्लोकम् 11వ श्लोकम् दुर्वारं द्वादशारं त्रिशत परिमिलत् षष्टिपर्वाभिवीतम् सम्भ्राम्यत् क्रूरवेगम् क्षणमनुजगदाच्छिद्य सन्धावमानम् चक्रं ते कालरूपम् व्यथयतु न तु माम् त्वत्पदैकावलम्बम् विष्णो कारुण्यसिन्धो पवनपुरपते पाहि सर्वामयौघात्। ॐ सर्वत्र गोविन्दनाम संकीर्तनम् गोविन्द गोविन्द नारायणाखिल गुरो भगवन् नमस्ते।